भगवद्गीते द्वितीय अध्यायः सांख्ययोगं। सञ्जयोवाच तं तदा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वा कश्मलमिदं विषमे सबुमस्थितम् अनाद्यजुष्टमैश्वर्यमहकीर्तिकरम् अर्जुन। क्लैप्यं मास्मकमपात नैदत्वयुपपद्यते शूद्रं कृतय दौर्बल्यं त्यक्तोदिष्ट परन्दप। अर्जुन उवाच कथं भीष्ममहं शङ्के द्रोणं च मधुसूदन। इषुभिः प्रतियोत्स्यामि भोजार्हावरिसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं मैक्षमभीकलोके। हत्वार्थकामांस्तु गुरूनिकैव भुञ्जीय भोगान् रुधिरप्रदिक्तान्। न चैतद्विद्म कदरन्नो करीयो यत्वा जयेम यदि वा नो जयेयुः। यानेव हत्वा न जिजीविषामस्ते अवस्थिता प्रमुखे धार्तराष्ट्राः। गार्बण्यदोषो भगतः स्वभावक पृच्छामि त्वां धर्मसम्मूढचेताः। यश्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नं न गे प्रपश्यामि ममावनुद्यात् यश्चोकमुच्चोषणमिन्द्रियाणाम् अवाप्य भूमा वशपत्नमृत्तं राज्यं सुराणामभिसाधिपत्यं। सञ्जयोवाच एवमुक्त्वा कृषिकेशं गुडाकेश परन्तप न्यो न योत्स्य इति गोविन्दं भुक्त्वा तूष्णीं बभूवः। तमुवाच कृषिकेश प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषेधन्तमिदं वचः। अशोक्या नन्वचोचस्त्वं प्रज्ञावादां च भाषसे कदा सुनकदाशुं च नानुशोचन्ति पण्डिताः। न द्वेवाकं जादुनाशं न त्वं नेमे जनाधिपाः। न चैव न भविष्याम सर्वे वयमतः परं देहिनो अस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्ते धीरस्तत्र न मुह्यते। मात्रा स्पर्शास्त कौन्तेय शीतोष्णसुखदुःखदाः आगमाभायिनो नित्यास्तां तिदिक्षस्व भारत। यं हीन व्यधयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सो अमृतत्वाय कल्पते। नासतो विद्यते भावो न भावो विद्यते सतः। उभयोरपि दृष्टो अन्तस्त्वन् यो सत्त्वदर्चिषिभिः। अविनाशी तु तद्विद्धि येन सर्वमिदं ततं। विनाशमव्ययस्यास्य न कच्चित् कर्तुमर्हते। अन्धवण्डयमे देहा नित्यस्योग्धा शरीरिणः अनाचिनो